ॐ सहना भवतु सहनौ हुनक्तु सह वीर्यं करबा वहै मा माविद्विषावहै ॐ शान्ति शान्तिः हरिः शान्ति, शान्ति, ॐ सहस्रशिरसं देवं विश्वाक्षं विश्वशम्भुवम् विश्वन्नारायणं देवमक्षरं परमं पदं विश्वतः परमानित्यं विश्वन्नारायणगं हरिं तः परमस्वरा सत्यं परं ब्रह्मपुरुषं कृष्णपिङ्गलम् ऊर्ध्वरितं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् ॐ सहनावतु सहनो भुनक्तु सह वीर्यं करवावहै मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः शान्ति হোত্রম পেজ ও নাই শ্রী রামকৃষ্ণ মঙ্গল শাসন ॐ मङ्गलं देशिकेन्द्राय यमेनं चक्रवर्तिने पराशक्तीस्वरूपिण्यै देव्ये मात्रे च मङ्गलं शक्यसन्धस्य भक्तस्य श्रीरामस्य सोनवे गदाधराय मेदिन्याम् अवतीर्णाय मङ्गलम् गदाधरसु नाम्ने च भक्त्यावेष्टितचेतसे अनादृत्यान्यविद्याय मङ्गलं ब्रह्मचारिणे भवतारणदक्षायाः सन्निधौ दक्षिणेश्वरे अपूर्वकालिकापूजा निरताय स्तु मङ्गलं मथुरानाथविश्वास सेवानिवृतचेतसे तपश्चरणशीलाय सायस्तु मङ्गलं साधकव्यायशन्दिष्ट सर्वाम्नाय शुवर्मने सर्वतन्त्रस्वतन्त्राय नित्यसिद्धाय मङ्गलं तपसि ब्रह्मचर्ये च या स्वस्य सह धर्मिनी तस्या श्रीशारदा देव्या भवतु मङ्गलं तोता पुरीयति प्राप्त चरमाश्रमहेतुके समाधौ निर्विकल्पाख्ये सुदीर्घस्थाय मङ्गलं स्थिताय मातुरादेशा जगदुद्धारकारणात् पूर्णाहन्ता स्थितौ भाव मुखे भवतु मङ्गलं पश्यते मातरं स्त्रीषु मृत्पिण्डं कञ्चनं तथा सर्वभूतेषु च ब्रह्म मायातीताय मङ्गलं सदा विरक्तानां यतीनां पुरतस्तु यः सदाशिवस्वरूपाय तस्मै भवतु मङ्गलं ब्रह्मानन्दादिशिष्यगणपूज्यपदायति तेषु दीप्तात्मबोधाय परमहंसाय मङ्गलं गर्जद्वेदान्तसिंहेन विवेकानन्दरूपिणा निद्रभूयिर्न कारितस्मै च मङ्गलं संसारसागरोत्तार चेतुभूताग्रिरे नवे गुरवे सर्वलोकानां रामकृष्णाय मङ्गलम् ॐ स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय मङ्गलं मङ्गलं गुरुदेवाय देव्यै मात्रे च मङ्गलं मङ्गलं भक्तवृन्देभ्यः सर्वलोकाय मङ्गलं मङ्गलं भक्तवृन्देभ्यः सर्वलोकाय श्रीवराधरस्तोत्रं पेज् वन् एय्ट् नैन्

वि वोद्धवरं सुखसात्मविशोद्ध विवोद्धवरं वि गदाधर ब्रह्म पर गदाधर मामि गदार ब्रह्म पर शतसौरिमुरारितरङ्गयुतंयुत युतभास्कर कोक्षिकृतं सुविशा न मामे गदा ध युगधर्मप्रवर्तकगुप्तनरं जनपावनगा शिशु सौम्यमगाम्यप्रणम्यवरं शिशु अघमोचन दोस्कृत मुक्ति करम् अघमोचन दोस्कृत मुक्ति करम् न हीनं पापमशेषगुणं योगच प्रविवार्तक कारकहरं योगच प्रविवार्तक कारकहरं प्रणमामि गदाधर ब्रह्म परं गदाधर

कदा धद सुगभीरसमाधिसमुद्रगतं कृतभक्तिविकाशनं विश्वहितं শ্রীনাথ ভগবদ্গীতা প্রথম অধ্যায় এক থেকে কুড়ি এক থেকে একুশ भगवता नारायणेन स्वयं व्याशेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वाम् अनुसन्दधामि भगवद्गीते भवद्वीषिणीं पशुदेवाशुतं देवं कंसचाणोरमरुदनं देवके परमानन्दं कृष्णं वन्दे जगद्गुरुम् अथ प्रथमोऽध्यायः अर्जुनविषादयोग धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामका पाण्डवश्चैव किमकुर्वत सञ्जय संजय। सञ्जयुवाच दृष्ट्वा तु पाण्डवानेकं व्यूढं दुर्जधनस्तदा आचार्यामुपसंगम्य राजा ब्रवीत् पश्यै तं पाण्डुपुत्राणाम् आचार्य महतिं च मम गूढं द्रुपदपुत्रेण तव शिष्येन धीमता अत्र शूरा महिश्वासा धीमर्जुन समायुधे युयुधानविराटश्च द्रुपदश्च महारथः धृष्टकेतुश्चकेतानः काशीराजश्च वीर्यवान् कुरोजित्कुन्तिभोजश्च शैवश्च नरपुङ्गवः युधामनश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रद्रौपदेयाश्च सर्व एव महारथः अस्माकं तु विशिष्टाय तन्निबोध्यजोत्तम नायका मम सैन्यस्य सङ्गार्थन् तन् प्रवीमिते भवान् भीष्मश्च कर्णश्च कृपश्च अश्वत्थामा विकर्णश्च क्षौमदत्ते सथैव च अन्ये च बहव शूरा मदर्थे त्यक्तजीविता नानाशस्त्रप्रहरणा सर्वे युद्धाविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं तिदमे बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथाभागमवस्थिता भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयनहर्षं कुरु वृद्धपितामहः सिंहनादम् विनद्वच्चै शङ्खं दद्मौ प्रतापवन् ततो शङ्खश्च पनवानकपोमुखा सहसैवाभ्यः हन्त सशब्दस्तु मुलोभवत् ततश्वेतैर्हैर्जुक्ते महती चन्दने स्थितौ माधवपाण्डवश्चैव दिव्यौ शङ्खौ प्रदत्मतु पाञ्चजन्मऋषिकेशो देवदत्तं धनञ्जय कौं्रं दद्मौ महाशङ्खम् भीमकरमामृकोदरः अनन्तविजयं राजा कुङ्क्तिपुत्र युधिष्ठिरः नकुलसहदेवस्य सुघशमुनिपुष्पकौ काश्च परमेश्वासः श्रीखण्डे च महारथः धिषद्गुम्नविराटश्च शतकीश्च पराजितः ध्रुपादाद्रौपदेयाश्च र्वश पृथिवीपते सौभद्रस्य महाबाहु शङ्खं दद्मुक्पृथक् पृथक् सघोषधार्तराष्ट्राणं हृदयाने व्यदारय नभश्च पृथिवीम् इव कुमूलो नो दयन् अथ व्यावस्थितं दृष्ट्वा धार्तराष्ट्रं कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डव ऋषिकेशं तदा वाक्यम् अर्जुनो वाच शेनयोरुभयोर्मध्ये रथं स्थापायमेत्युत वसुदेवाशुतं देवं संसचाणोरमर्दनं देवके परमानन्दं कृष्णं वन्दे जगद्गुरुं मूकं करोति पङ्गुमलङ्घायति गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् তিনশো তিন সঙ্গীত সংগ্রহ আবার যদি এলে হরি ਸ਼ੋਨੇ ਸ਼ਬਦ ਸਾਚੇ ਲਈ ਵਿਅਚ ਜੇ ਜਾਂ ਤੀਰ ਰਾਤ ਨਾਈ कृष्णार्पणमस्तु जय श्री गुरु महाराज जी के जय जय महामाय के जय जय स्वामी जी महाराज जी के जय जय रघुवीर शीतला गंगा माई के जय